अर्गलास्तोत्रम्। अस्य श्री अर्गलास्तोत्रमन्त्रस्य विष्णुः ऋषिः अनुष्टुप् छन्दः श्रीमहालक्ष्मीर्देवता मन्त्रोदित देव्यो बीजम् नवार्णो मन्त्रशक्तिः श्रीसप्तशती मन्त्रस्तत्त्वम् श्रीजगदाम्बा प्रीत्यर्थे सप्तशती पठां गत्वेन जपे विनियोगः। ॐ बन्धूककुसुमाभासां पञ्चमुण्डादिवासिनीं स्फुरच्चन्द्रकलारत्नमुकुटां मुण्डमालिनीं त्रिनेत्रां रक्तवसनां विनोन्नतघटस्तनीं पुस्तकं चाक्षमालां च वरं च भयकं क्रमात् ददतीं स्मरे नित्यमुत्तराम्नायमानिताम्। अथवा या चण्डी मधुकैटभादि दैत्यदलनी या महिषोन्मालिनी या धूम्राक्षेण चण्डामुण्डमधनी या रक्तबीजासनी शक्तिः शुम्भनुशुम्भदैत्यदलनी या सिद्धिधात्री परा सा देवी नवकोटिमूर्तिसहिता मां पातु विश्वेश्वरी। ॐ नमः चण्डिकायै। मार्कण्डेय उवाच। ॐ जयत्वं देवी चामुण्डे जयभूतापहारिणी जय सर्वगते देवी कालरात्रि नमोऽस्तु ते। मधुकैटभविद्रावि विधातृवरदे नमः। ॐ जयन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गा शिवा क्षमा धात्री स्वाहा स्वधा नमोऽस्तु ते। रूपं देहि जयं देहि यशो देहि दिशो जहि। महिषासुरनिर्नासि भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि दिशो जहि। धूम्रनेत्रवधे देवी धर्मा कामार्थदायिनी रूपं देहि जयं देहि यशो देहि दिशो जहि। रक्तबीजवधे देवी चण्डामुण्ड विनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि। निशुम्भशुम्भनिर्नासि त्रैलोक्यसुभदे नमः। रूपं देहि जयं देहि यशो देहि दिशो जहि। वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि दिशो जहि। अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि। नतेभ्यः सर्वदा भक्त्या चापन्ने दुरितापहे रूपं देहि जयं देहि यशो देहि दिशो जहि। सुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि। चण्डिके सततं युद्धे जयन्ती पापनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि। देहि सौभाग्यम् आरोग्यं देहि देवी परं सुखं रूपं देहि जयं देहि यशो देहि दिशो जहि। विदेहि देवि कल्याणं विदेहि विपुलां श्रियं रूपं देहि जयं देहि यशो देहि दिशो जहि। विदेहि दुषितां नाशं विदेहि बलमुच्छकैः रूपं देहि जयं देहि यशो देहि दिशो जहि। सुरासुरशिरोरत्न निघृष्ट चरणेऽम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि। विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं च मां कुरु रूपं देहि जयं देहि यशो देहि। द्विषो जहि। देवी प्रचण्डदुर्दण्डा दैत्यदर्प निगाधिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि। प्रचण्डदैत्यदर्पघ्ने चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि द्विषो जहि। चतुर्भुजे चतुर्वक्त्रा संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि। कृष्णेन संस्तुते देवी शश्वत् भक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि। हिमाचलसुतानाथा संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि। इन्द्राणिपतिसद्भावा पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि। देवी भक्तजनोद्धाम दत्तानन्दोदयोऽम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि। भार्यां मनोरमां देहि मनोवृत्तानुसारिणीं रूपं देहि जयं देहि यशो देहि द्विषो जहि। तारणीं दुर्गा संसारसागरस्याचलोद्भवे रूपं देहि जयं देहि यशो देहि द्विषो जहि। इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः सप्तशतीं समाराज्य वरमाप्नोति दुर्लभम्। इति श्री अर्गलास्तोत्रं समाप्तम्।